श्रीगुप्तकुलदेवी स्तोत्रम्। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै गुप्तरूपेण या नित्यं कुलस्य परिपालिका। अनुगृह्णातु सा देवी श्रद्धा भक्ति समन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धा भक्ति समन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धा भक्ति समन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता। भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां। भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि। मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसु तुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धा भक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसु तुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धा भक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसु तुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धा भक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां। शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी। श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं। शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां। शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय। शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी। श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं। शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां। शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी। श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीं अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरं। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं। शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। नमामि कुलदेवीं तां गुह्यरूपां सनातनीं कुलसंरक्षणकर्त्रीं तां शक्तिं वन्दे शिवप्रियां। या देवी कुलमध्ये तु सूक्ष्मरूपेण संस्थिता भक्तानां हितकारिण्यै नमस्ते करुणामयी। वंशवृद्धिप्रदां देवीं कुलदोषविनाशिनीं शरण्यां शरणं यामि मातरं भक्तवत्सलां। गृहे गृहे स्थितां देवीम् अदृश्यां च निरामयां रक्षन्तीं सर्वदा भक्तान् प्रणमामि पुनः पुनः। दुर्गां दुर्गतिनाशाय शक्तिं कुलहितैषिणीं स्मरामि हृदि नित्यं तां भयानां विनिवारिणीं। यस्या दृष्ट्या विनश्यन्ते दारिद्र्यं विघ्नसञ्चयाः सा मे कुलाधिदेवी च चेतसि स्यान्निरन्तरम्। पितृप्रीतिप्रदां देवीं श्राद्धकर्मसुतुष्टिदां कुलमार्गप्रदर्शिन्यै नमो देव्या महेश्वर्यै। गुप्तरूपेण या नित्यं कुलस्य परिपालिका अनुगृह्णातु सा देवी श्रद्धाभक्तिसमन्वितं। शिवेन सहितां देवीं मूलशक्तिं सनातनीं वन्दे कुलाधिदेवीं तां चिरं मे हृदि संस्थितां। श्रीगुप्तकुलदेवी स्तोत्रम्।